जयतु श्रीरामः। वयमिदानीम् अरसवल्ली सूर्यनारायणक्षेत्रे स्मः। द्वापरयुगे यदा अस्मिन् क्षेत्रे अनावृष्टिरासीत् तदा बलरामः स्वलाङ्गलेन नागावली इति नदीम् आनीय तत्र नदीतीरे 5 रुद्रात्मकलिङ्गानि अत्र प्रतिष्ठापनं कृतवान् इति। तदा तद्द्रष्टुं सर्वे देवताः स्वर्गात् अवरुह्य अत्र दर्शनं कृत्वा प्रत्यागताः। इन्द्रः किञ्चित् विलम्बेन आगतः, रात्रौ आगतः। रात्रौ यदा दर्शनं कर्तुम् अन्तः प्रविशति स्म नन्दीश्वरः तं निवारयति। तदापि धार्ष्ट्येन यदा अन्तः गन्तुं प्रयत्नं करोति तदा तं नुदति। तेन अधः पतितः इन्द्रः तदा अस्वास्थ्यमासीत्। तद्दिने रात्रौ स्वप्ने सूर्यनारायणः तम् उक्त्वा अहम् अत्र अस्मि, मम आराधनां कुरु, तेन भवतः स्वास्थ्यं भवति इति यदा उक्तं तदारभ्य इन्द्रः अत्र सूर्यनारायणम् आराधनां कृतवान् इति क्षेत्रमाहात्म्यम् अत्र फलके लिखितं वर्तते। तथैव उत्तरायणे दक्षिणायने अपि प्रथमकिरणं सूर्यनारायणस्य पादभागतः शिरोभागपर्यन्तम् अत्र आयाति इति अत्र क्षेत्रस्य विशेषः। तत्रैव देवस्थानस्य पुरतः इन्द्रपुष्करिणी इति वर्तते, अत्र स्वीज अनुष्ठानमपि कर्तुं शक्यते। जयतु श्रीरामः, जयतु भारतं, जयतु संस्कृतम्।